पिस्मरन् भावन् त्यजत्यन्ते कलेवरं कौन्तेय सदा तद्भावभावितः यं वापिस्मरन् भावन् या तव अनुस्वारं नासिकय उच्चारण ना पक्कन यातो अक्षरं न యై తర్వాత యో ఇక్కడ అనుస్వారము నాసిక వ ఉచ్చారణ పక్కన వాతో పదము ఉన్నది కాబట్టి ఆఘాత రామీద ఆఘాత అనుస్వారం ఉచ్చారణ వా वापि स्मरन् भावन् त्यजत्यन्ते कलेवरं त्यजत् यन्ते त्यजत्य ताकियावतु त्यजत् अनिमुन्दु मुदु पोल्लु पलकि तर्वात यन्ते त्यजत्यन्ते कलेवरं त्यजत्यन्ते कलेवरम्

सदा तद्भाव दाकि किमः भावतु तद्भाव भा सदा तद्भावभावितः तत्सदिशि श्लोकं मद्भगवद्गीतायसुवापि उपनिषत्सु बरह्यजद्याया कलेवरं योगशास्त्रमेवैष्णकार्जुनस्य सदति लज्ज्ञानविज्ञानो नाम